వెల్కమ్ టు ఈ పాఠశాల ఈ పీ జీ పాఠశాల కృతే స్వాగతం వ్యాహరా మన నామే రామకృష్ణ తిరుపతిస్థ రాష్ట్రీయ సంస్కృత విద్యాపీఠస్ వ్యాకరణ విభాగే ఆచార్యోస్మి సంప్రతి మహాభాష్య మహాభాష్యపత్రత్యా శబ్దానుశాసనూషంగిక ప్రయోజనా విషయ प्रचलति तत्र वन, पूर्वतने पाठे तेऽसुराः दुष्टः शब्दः यदधीतम् इत्येवम् त्रयाणाम् आनुषङ्गिकप्रयोजनानां विषये अस्माभिः विचारः कृतः सम्प्रति

भोगः नाम सुखसिद्ध्यर्थम् ये भोगाः अस्माभिः अनुष्ठीयन्ते सह सुखभोगः भवति मुख्यम् प्रयोजनम् इति अन्येच्छा अनधीन इच्छाविषयत्वम् सुखभोगे वर्तते अयम् सुखभोगः कथमायाति इति चेत्

मानि च भूयः शब्दानुशासनस्य प्रयोजनानि ते सुराः दुष्टः शब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिम् कुर्वन्ति यो वा इमां चत्वारि उतत्वः सक्तुमिव सारस्वतीं

यदधीतम् इति तृतीयम् च प्रयोजनम् आहत्य त्रीणि आनुषङ्गिकानि प्रयोजनानि एतावता विचारिता सम्प्रति यस्तु प्रयुङ्क्ते इत्यादीनाम् आनुषङ्गिकप्रयोजनानाम् विचारः अस्मिन् पाठे क्रियते यस्तु प्रयुङ्क्ते यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान यथावत् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र वाग्योगविद्दुष्यति चापशब्दैः इत्येवम् यस्तु प्रयुङ्क्ते इत्याख्यं यत् आनुषङ्गिकप्रयोजनम् तत्प्रयोजनम् इत्थम् वर्णितम् भगवता भाष्यकृता पतञ्जलिना एतत्प्रयोजनसम्बद्धतया वक्तव्यमस्ति यथा एकः पूर्वपरयोः इति सूत्रे भाष्ये एकशब्दः सम्यग् ज्ञातः सुष्ठुप्रयुक्तः शास्त्रान्वितः स्वर्गे लोके कामधुग्भवति इत्युक्तं भगवता पद्मञ्जलिना एकः पूर्वपरयुतसूत्रे भाष्ये अत्र सम्यक् ज्ञातः इत्युक्ते सम्यक्त्वेन ज्ञातः अर्थात् साधुत्वेन ज्ञातः शास्त्रान्वितः इत्युक्ते शास्त्रव्युत्पादनमार्गेण अनुसंहितः सुप्रयुक्तः शिक्षोक्तरीत्या नाम पाणिनीयशिक्षापाठाद्युक्तरीत्या प्रयुक्तः यः शब्दः सः स्वर्गे लोके नाम इन्द्रलोके कामधुग् भवति इत्युक्ते स्वाभिलषितान् पूरयति इत्यर्थः इति एकः शब्दः सम्यग् ज्ञातः वचनस्य आशयः एवञ्च सम्यक् ज्ञातः एकोऽपि शब्दः अर्थबोधाय सुप्रयुक्तः सन् स्वर्गं नाम धर्मं प्रापयति इत्युक्ते तर्हि सर्वेषां शब्दानां ज्ञाने नाम व्याकरणशस् ज्ञानपूर्वके प्रयोगे किमुत वक्तव्यं नाम कियान् वा धर्मः प्राप्नोति इति किम् वा वक्तव्यम् इति अत्र शास्त्रान्वितः इति कथनेन शास्त्रस्मरणपूर्वकम् यः साधून् शब्दान् प्रयुङ्क्ते सः धर्मभाक् भवति इत्युक्तम् एवञ्च यस्तु प्रयुङ्क्ते इति यद्वचनम् वर्तते तस्यैव अनुवादकम् इदं वचनम् एकशब्दः सम्यक् ज्ञातः इत्यादि इदञ्च वचनं व्याकरणशास्त्राध्ययनस्य अभ्युदयहेतुत्वम् अर्थात् अदृष्टद्वारा पुरुषार्थसाधनत्वं बोधयति यस्तु प्रयुङ्क्ते इत्यादिप्रयोजनम्

हुई हरणे इच्छस्पां धातो हो भावे इदसूत्रेण गैयं प्रत्यया क्रियते एवं व्यवहार शब्दानिष्पन्ना कोषे कुछ यथा विनाना अर्थे अवसंदेहे हरनम हार उच्यते नाना संदेह हरनात व्यवहार इतिस्मृदा अत्यन्तम् स्पष्टतया व्यवहारशब्दस्य व्युत्पत्तिः अत्र प्रदर्श्यता कथं विनानार्थे नानार्थे नाम व्यवहारः इत्यत्र वि इत उपसर्गः यः वर्तते सः उपसर्गः वि इत्युपसर्गः नानार्थबोधकः नाम बहुत्वम् नानात्वम् इत्यस्मिन्नर्थे विशब्दः वर्तते इति वि अनन्तरम् अव इति वर्तते व्यवहारः इत्यत्र अवा इति शब्दस्य सन्देहः इत्यर्थः अनन्तरम् हारः इति वर्तते हरणम् हारः एतावता किं जातम् वि अव हार एतेषाम् त्रयाणाम् मेलनेन हरणम् अत एव नानासन्देहहरणात् व्यवहार इति स्मृतः इति कोशवचनं क्वचिदुक्तम् व्यवहारस्य महिमा कीदृशः भवति इत्युक्ते न कश्चित् कस्यचिन्मित्रम् न कश्चित् कस्यचिद्रिपुः व्यवहारेण जायन्ते मित्राणि रिपवस्तथा नाम जन्मतः न कोऽपि पुरुषः न कस्यापि मित्रम् भवति एवम् जन्मतः न कोऽपि जनः अन्यस्य कस्यापि जनस्य शत्रुः अपि न भवति अस्माकम् शब्दव्यवहारः यथा भवति तम् व्यवहारमाश्रित्य मित्राणि एवम् शत्रवश्च भवन्ति इति शब्दव्यवहारः जीवने अत्यन्तं मुख्यः पुनरेकवारमि श्लोकं पश्यामः यथा न कश्चित् कस्यचिन्मित्रम् न कश्चित् कस्यचिद्रिपुः व्यवहारेण जायन्ते मित्राणि रिपवस्तथा अत्र कुशलः इति शब्दः अस्ति

निपुणः अभिज्ञः विज्ञः निष्णातः शिक्षितः विज्ञानिकः कृतमुखः कृती इत्येते शब्दाः कुशलशब्दस्य पर्यायाः इति एवं स्थिते कुशलशब्दस्य व्युत्पत्तिः बहुभिः प्रकारैः प्रदर्श्यत यथा कौ अर्थातु पृथ्वीयाम् इति अर्थः गोत्रा कुह पृथ्वी पृथ्वी क्षमाव निर्मे निर्वेदिनीमहि इति कोशः कुहु इत नाम पृथ्वी इति अर्थः पृथ्वीयाम् कौ नम पृथ्वीयाम् शलति चलति शलतव इति कोशलः अथवा कौ पृथ्वीयाम् शलयति

अधीतव्याकरणः इत्यर्थः अनन्तरं यस्तु प्रयुङ्क्ते कुशलो विशेषे इति वर्तते अत्र वि इत्युपसर्गपूर्वकात् शिशुधातोः घञ्पर्ते कृते विशेष इति शब्दः भवति अतिशयः इत्यर्थः प्रकृते विशेषे नाम

इत्येवम् श्रावयति चेत् मम वस्तुतः वक्तुः उद्दिष्टं वर्तते तुरगः तत्र प्रवृत्तिनिमित्तत्वेन आश्रितः तुरगत्वम् अतः तालव्यशकारः प्रयोक्तव्यः तस्मिन् अर्थे दन्त्यसकारः प्रयुज्यते चेत् अश्वः इति असाधुरेव किन्तु स एव अश्व इति शब्दः अर्थान्तरे साधुर्भवति यथा न विद्यते स्वम् धनम् यस्य सः अश्वः तत्र सः शब्दः साधुेव नास्ति शङ्क अतः अर्थविशेषे नाम कस्मिन् अर्थे मया अयम् शब्दः प्रयुज्यते त्वरगः इत्यस्मिन् अर्थे प्रयुज्यते चेत् नाम प्रयोक्तुम् इष्टश्चेत् तर्हि ಶಕಾರ ಘಟಿತತೆಯ ತಾಳವ್ಯಸಕಾರಘಟಿತತೆಯ ಪ್ರಯೋಗ ಕರ್ತವ್ಯ ನೋ ದಸಘಟಿತತೀ ಅಸ್ವಹ ಇ ಶಘಟಿ ಸಾಧುರೇವ ಅಸಾಧುರಿ ನೋಚ್ಯತೆ ಅರ್ಥವಿಶೇಷಣಿಷ್ಟ ವಿವಕ್ಷಿ ತೂ ತಾಳವ್ಯ ಶಕರೇತ ಪ್ರಕ್ರಿಯ सैव प्रक्रिया अर्थविशेषशब्देन अत्र व्यवह्रियते अनन्तरम् कुशलो कुशलोविशेषे शब्दान् यथावत् व्यवहारकाले इति वर्तते यथावत् नाम किम् इति चेत् अत्र किञ्चित् वक्तव्यमस्ति केचन वर्णदोषाः उक्ताः महाभाष्ये कथम् इत्युक्ते संवृतः कलः ध्मातः एणीकृतः अम्बूकृतः अर्धकः ग्रस्तः निरस्तः प्रगीतः उपगीतः क्ष्णः रोमशः इत्येवम् द्वादशवर्णोच्चारणे दोषाः प्रोक्ताः इतरेषां मते षोडशदोषाः सन्ति सम्प्रति

सः एकः उच्चारणदोषः एवम् द्वितीयः कलः इति कलविसर्गः स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः नाम यथा अकुहविसर्जनीयानाम् कण्ठः इत्येवं रीत्या तत्तद्वर्णानाम् स्थानानि कण्ठादीनि प्रोक्तानि तत्र उच्चारण अज्ञानवशात् एकस्मिन् स्थाने प्रयोक्तव्ये कश्चन वर्णः तस्य पुरुषस्य तस्मिन् स्थाने न उत्पद्यते स्थानान्तरे उत्पद्यते चेत् स एव कलः इति स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः अस्यैव काकलिकम् इत्यपि व्यवहारः एवं ध्मातः श्वासभूयिष्ठतया ह्रस्वोऽपि दीर्घ इव लक्ष्यते नाम एकैकस्यापि एक वर्णस्य तत्र श्वासः यावान् अपेक्षितः तावानेव स्वीकर्तव्यः ततोऽप्यधिकतया श्वासं स्वीकृत्य यदि उच्चार्यते चेत् ह्रस्वोऽपि वर्णः श्वासाधिक्यवशात् दीर्घैव श्रूयते स एव दोषः ध्मातः इति एवम् एणीकृतः

व्यक्तोपि यद्यपि सः उच्चारितवान् स वर्णः बहिरागतः किन्तु अन्तर्मुखः इव श्रूयते चेत् तस्य अम्बूकृतः इति व्यवहारः यथा अमरकोषे अम्बूकृतं सनिष्ठीवं तत्र तु अर्थान्तरे अमरकोषे प्रयुक्तं वर्तते भवतु एवम् अर्धकः दीर्घोऽपि ह्रस्वयो यत्र लक्ष्यते इतस् पूर्वं धवाताय इत्युक्ते श्वासो बोयिष्ठतय ह्रस्वोपि दीर्घैव अत्र तद् विपरीतं दीर्घोभयत् ह्रस्वैव उचार्य श्रुयते चेत् सभवति अर्धकः इति दोषः एवम् ग्रस्थः जिह्वामोले निगृहीतः इदमेव अमरकोश उक्तं लुप्तवर्णपदं ग्रस्थं इति ಜಿಹ್ವಾಮೂಲೇನುಗೃಹೀತ ನಮ್ಮ ಜಿಹ್ವಾಮೂಲೇ ಗೃಹೀತ ವರ್ತದೆ ಬಹು ಸ್ಪಷ್ಟ ನಿರಸ್ತ ದೋಷ ನಿಷ್ಠುರ ನಿರಸ್ತ ತ್ವರಿತೋದಿತಮರಕೋಶ ನವ ದೋಷ ಪ್ರಗೀತ ಸಾಮವದುಚ್ಚ ನಮ ಹವ ಯ ಉಚ್ಚಾರಣೀಯ ದೀರ್ಘ ಯಥೀಯ ಪೃಥ್ ಯಥಾರಣೀಯ

ವರ್ಣೆ ಕಂಪ ಇವತ್ತು ಗಂಭೀರ ವರ್ಣಾರಣಸರೆ ತಾವತ್ ಗಾಂಭೀರ್ಯಪೇಕ್ಷೆ ಗಂಭೀರತೆಯ ಉಚ್ಚಾರಿತಮಸಿ ವರ್ಣಾಂತರಸನ್ನ ಇಕಾರೋಪಿ ಉಕಾರವತ್ ಉಚ್ಚಾರ್ಯತೆ

यत्र श्रूयते तत्र विकर्णः इत्येवं रीत्या षोडशवर्णोच्चारणदोषाः सन्ति एतादृशवर्णोच्चारणदोषरहितत्वेन प्रयुज्यते चेत् तत्र भवति यथावत् इति एवञ्च शब्दान् यथावत् प्रयुङ्क्ते इत्यस्य एतादृशसंवृतादिदोषरहिततया प्रयुङ्क्ते इत्यर्थः इदानीं पश्यामः यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र इति सः इत्युक्ते व्यवहारकाले तत्तदर्थविशेषे संवृतादिदोषरहिततया तत्त इतः पूर्वमुक्तया रीत्या वाचः योगः नो प्रकृतिप्रत्ययविभागेन अर्थविशेष परतया यः वेत्ति सः

सुखानि अनुभूय ततः स्वर्गादि उत्तमे लोके उत्कर्षं प्राप्नोति इत्यर्थः स एव पुरुषः नाम व्याकरणमधीत्यापि इत्यर्थः अपशब्दैः इत्युक्ते अपशब्दप्रयोगैः दुष्यति अपराध्यति इति श्रुत्यर्थः अतः यः व्याकरणमधीतवान् सः अवश्यं साधून् शब्दान् प्रयुञ्जीत

अपशब्दानपि असौ जानाति यथैव हि शब्दज्ञाने धर्मः एवम् अपशब्दज्ञाने अधर्मोऽपि भवति इति अथवा भूयानधर्मः प्राप्नोति भूयांसो अपशब्दाः अल्पीयांसः शब्दाः इति एकैकस्य शब्दस्य बहवो अपभ्रंशाः तद्यथा ಇತ್ಯಸ್ಯ ಗಾವಿ, ಗೋಣಿ, ಗೋತ ಗೋಪೋತಿಮಯ ಅಪಭ್ರಂಶಾಂತ ಅಥ ಯೋಗವಿತ್ವತಿ ಅಜ್ಞಾನ ಶರಣಂ ನಮ್ಮ ಪ್ರಕೃತಿ ಪ್ರತಿವಿಗಾ ಜ್ಞಾನ ಯಾವುದೇ ತುಾನವಶಾತ್ನ ಸಹ ನೀಯತೆ ಅಕ್ಷೇಪ ಕೃತ अयं दृष्टान्तः समीचीनः नास्ति इति कथम् इत्युक्ते विषम उपन्यासः न अत्यन्ताय अज्ञानं शरणं शरणम् भवितुमर्हति अयम् लौकिकदृष्टान्तः अत्यन्तं रमणीयः इत्युक्ते यो हि अजानन्वै ब्राह्मणं हन्यात् सुरां वा पिबेत् सोऽपि पतित एव स्यात् इत्युक्ते न ब्राह्मणो हन्तव्यः इति श्रुतिः ನಮ್ಮ ಬ್ರಾಹ್ಮಣ ನ ಕರ್ತವ್ಯ ಐತಿ ಸಹ ಯದ್ಯಪಿ ಅಯಂ ವಿಧಿ ವರ್ತದೆ ನಮ್ಮ ನಿಷೇಧ ವರ್ತನೆ ನ ಬ್ರಾಹ್ಮಣ ಹಂತವ್ಯೂ ಅಜ್ಞಾನವಶಾತ್ ಕಚಿತ್ ಬ್ರಾಹ್ಮಣಸುತಂಚೇತ್ ಸಹ ಪಾಪ ಅನುಭವತಿ ಪ್ರಶ್ನ ಏನು ನುರ ಪಿಬೇತ್ ಇತಿ ನಮ್ಮ ಸುರಪನ ನ ಕರ್ತವ್ಯ ಅಜ್ಞಾನವಶಾತ್ ಸುರಪನ

यः वाग्योगवित् विज्ञानं दस्य सतु तस्य शरणं स तु विज्ञानेन तस्य यत् पापम् आयाति तस्य कर्तुं प्रभवति इति तदनन्तरं कश्चन प्रश्नः अर्थात् काचन जिज्ञासा विहिता एतावत्पर्यन्तम् भवद्भिः यस्तु प्रयुङ्क्ते कुशलो विशेषे इत्यादिकमुक्तम् कुत्र इदम् पठितम् इति

किञ्च भोः श्लोकाः अपि प्रमाणम् आम् तत्र कः संशयः श्लोकाः अपि प्रमाणत्वेन स्वीक्रियन्ते एव किञ्चातः इति चेत् यदि प्रमाणं यदि श्लोकोऽपि प्रमाणतया स्वीक्रियते चेत् अयमपि प्रमाणं भवितुमर्हति तर्हि मयापि एकः श्लोकः श्रुतः सोऽपि प्रमाणत्वेन स्वीक्रियेत इति कोऽसौ श्लोकः इत्युक्ते यदुदुङ्गुरवर्णानां ఘటనా మండలం మహత్ పీతన్న గమయేత్ స్వర్గం కం త్రతుగతం నయే శ్లోకస్ అయోపీ శ్లోక ప్రమాణభూ వా అ్లోకస్యమర్థినీషు కలశీషు స్థితం సురా ద్రవ్యం పీతం పీతం స్యా తనకర్తీ స్వర్గం నేతు ప్రభవతి ಗಮೇತ್ ತರ್ ಸೌರಾಮಿ ಯಾಗೇ ಪಾತ್ರಸ್ಥ ಸ್ವಲ್ಪ ಸುರ ದ್ರವ್ಯ ಕಥಂ ಸ್ವರ್ಗನ್ನೇಷ್ಯತಿ ತಯ ಲೋಹಿನು ಕಲಶೀಷು ಸ್ಥಿತಿ ಸುರ ನಮ್ಮ ಬಹು ಭೂರಿ ತದೇವ ಸ್ವರ್ಗನ್ನ ಗಮನ ಚೇತ್ ಸೌತ್ರಾಮಣಿಯಾಗೆ ಪಾತ್ರಸ್ಥಂ ಸ್ವಲ್ಪ ಸುರ ದ್ರವ್ಯ ಕಥಂ ಸ್ವರ್ಗ ನೇಷ್ಯತಿ

पञ्चमम् आनुषङ्गिकप्रयोजनम् यथा अविद्वांसः अविद्वांसः प्रत्यभिवादे नाम्नो ये न ना प्लितुम् विदुः कामं तेषु तु विप्रोष्य स्त्रीष्विवायमहम् वदेत् इति अयमाशयः प्रत्यभिवादे अशूद्रे इत्येकम् सूत्रं भगवता पाणिना प्रणीतम् अशूद्रविषये प्रत्यभिवादे यद्वाक्यम् तस्य टेः प्लुतः भवति तत्सूत्रार्थः टि नाम किम् अचोन्त्यदि टि अचामध्येयो अन्त्यः सः अधीयस्य तत् टिसंज्ञम् स्यात् इति नाम प्रत्यभिवादे अर्थे प्लुतः उक्तः प्रत्यभिवादो नाम इत्युक्ते अभिवादन अनन्तरं प्रयुज्यमानम्

प्रत्यभिवादने इदं वाक्यं प्रयोक्तव्यं यथा आयुष्मान् भवदेव दत्ता प्लुतः तत्र कर्तव्यः प्रत्यभिवादेशूद्रे इति अस्मिन् सूत्रे एकम् वार्तिकम् पठितं यथा स्त्रियाम् न नाम स्त्रीणां विषये तु प्लुतः न कर्तव्यः इति यथा अभिवादये गार्ग्यहं गार्गी नाम्नि काचन स्त्री आगत्य कञ्चन पुरुषम् अभिवादयते तदेव रीत्या सा वदति अभिवादये, अभिवादये गार्ग्यहम् तदानीं प्रत्यभिवादवाक्ये आयुष्मती भव गार्गि तावदेव वक्तव्यं तत्र पुरतः न उच्चारणीयः एतद्वार्तिकलब्धार्थ एव नाम स्त्रियाम् न

व्याकरणविदुषः एव ग्रहणम् अतः व्याकरणशास्त्रं ये न जानन्ति न विदन्ति ते प्रत्यभिवादे प्रत्यभिवादनवेलाय प्रत्यभिवादेयशूद्रीदसूत्रानुसारेण प्लुतमुच्चारयितुं न जानन्ति के न जानन्ति ये व्याकरणशास्त्रं न विदन्ति ते अतः तेषां सकाशे नाम तादृशानाम् अवैयाकरणानां सकाशे

किमपि विशिष्टम् वाक्यम् सः प्रयुङ्क्ते तत्तु अत्यन्तं शोभते इति विचिन्त्य सः तादृशस्य वैयाकरणस्य सकाशे एव गत्वा ततः प्रत्यभिवादनम् अभिलषति अतः यस्तु व्याकरणशास्त्रप्रक्रियाम् जानाति स एव प्रत्यभिवादनवेलायाम् प्लुतमुच्चारयितुम् प्रभवति अतः तस्य पुरुषस्य सकाशे नामगोत्रोच्चारणपूर्वकम् मया अभिवादनं कर्तुं शक्यते स एव वैयाकरणः आयुष्मान् भवदेव दत्ता इत्येवम् प्लुतम् कर्तुम् प्रभवति इति सः निश्चिनोति अतः प्रत्यभिवादे प्लुतोसिद्ध्यर्थम् व्याकरणशास्त्रम् अध्येतव्यमेव अत एव उक्तम् स्त्रीवन्मा भूमा इत्यध्येयं व्याकरणम् इति इत्य। यथा स्त्रीषु नामगोत्रात् गोत्रोच्चारणपूर्वकम् अभिवादनं न क्रियते పూర్వక్త్యా అయమహం నమామి అభినయమాత్రియతే తవ్వత్స వ్యవహర్త్యం ఏ ప్లత ప్రక్రియా తత్ర కేవలం అయమహం నమామి తావే వంగోత్రోారణపూర్కం అభివాదం నకర్తవ్యం ఇది एवम् रीत्या करणेन तद्वत् करणेन इत्युक्ते केवलं नाम नाम अभिवादये अहम् तावदेव इति कथनेन सूचितशास्त्र अज्ञानित्वकृत अपमानप्रयुक्तदुःखभाजः वयम् मा भूम सः मत्सकाशे अभिवादनम् न करोति कुतः अहम् पृथम् जानामि इति हेतोः इत्येवम् किञ्चित् अपमानम् अनुभवति प्रत्यभिवादयेत अतः तादृशस्य अज्ञानित्वकृत अपमानप्रयुक्तदुःखनिवृत्तये व्याकरणशास्त्रमध्येतव्यम् इति अत्र प्रश्नः भोः कश्चन श्लोकः अस्ति यथा मनुस्मृतौ आयुष्मान् भव सौम्येति वाच्यो विप्रोभिवादने अकारस्यास्य नाम्नोऽन्ते वाच्यः पूर्वाक्षरः प्लुतः इति नाम पूर्वोक्ते एव अर्थः यस्तु कस्यचन सकाशे आगत्य अभिवादनं करोति चेत् प्लुतो आयुष्मान् भव सौम्येति वाच्यो विप्रो अभिवादने

इत्युक्ते पुनः ऊकालो झरस्वदीर्घप्लुतः इति सूत्रार्थः तेन अवश्यं ज्ञातव्यः नाम एकमात्रो भवेद्वरस्वः द्विमात्रो दीर्घ उच्यते त्रिमात्रस्तु प्लुतोज्ञेयः व्यञ्जनं त्वर्धमात्रकम् ऊकालो झरस्वदीर्घप्लुतः एकमात्राकालिकः वर्णः ह्रस्वः द्विमात्राकालिकः अच् दीर्घः त्रिमात्राकालिकः अच् प्लुतः इत्येवम् प्रीत्या अयम् वर्णः ह्रस्वः अयम् दीर्घः अयम् प्लुतः इति तस्य ज्ञानं कदा भवति व्याकरणशास्त्राध्ययनेनैव इति हे हेतोः मनुस्मृतिवचनम् यद्यपि वर्तते किन्तु प्लुतः कर्तव्यः इति मनुना उक्तम् किन्तु सः प्लुतो नाम कः इत्युक्ते एतदर्थम् अवश्यम्

विभक्तिशब्दवाच्यः कः इति प्रश्नः नाम व्याकरणशास्त्ररीत्या प्रकृतिः द्विविधा भवति धातुरूपा प्रकृतिः एवम् प्रातिपदिकरूपा प्रकृतिः इति तत्र धातुरूपा धातरूप, या प्रकृतिः ततः वर्तमाने लट् इत्यादिभिः सूत्रैः ये लकाराः विहिताः तेषां लकाराणां स्थाने तिप्तस्झिसिप्तस्थमिब् स्मस्ताञ्झथासाम् द्विड्वयि मयि इत्येवम् अष्टादश आदेशाः उक्ताः तत्तल्लकाराणाम् स्थाने तिबादयः इत्युच्यते किञ्चित् पार्श्वे स्थापयामः एवम् प्रातिपदिकरूपा या प्रकृतिर्वर्तते राम इत्यादि प्रातिपदिकरूपा या प्रकृतिः तत्र सौजसमूच्छस्ताभ्याम् भिस्न्येभ्याम् भिस् नसिभ्याम् भिस् नसोऽसा ङोऽसु इति सूत्रेण सु औजस् इत्य सूत्रे इत्येवमादयः एकविंशतिः प्रत्ययाः उक्ताः प्रातिपदिका अनया रीत्या प्रातिपदिकाद्विहिताः ये स्वादयः एकविंशतिः प्रत्ययाः धातोः विहिताः ये अष्टादश तिङ्प्रत्ययाः एतेषाम् उभयेषाम् विभक्तिसंज्ञा विभक्तिश्च सुप्तिङौ विभक्तिसञ्ज्ञौ स्तः इत्येवम् एतेषाम् विभक्तिसंज्ञा उक्त अत्र विभक्तिं कुर्वन्ति इति वर्तते ുക്രതി കുറത്തുറന്ത പ്രയോ ലിങ്ങേലേറ്റ് സൂത്രാസാരേണ ലേറ്റ് ല അത്ര പ്രയുക്ത വിഭക്തി കൂടാതി വിഭക്തി കഥം വിഭക്തി കൂര്യു भगवता भाष्यकृता प्रोक्तम् याज्ञिकाः पठन्ति प्रयाजाः सविभक्तिकाः कार्याः इति याज्ञिकाः इत्युक्ते यज्ञकाण्डभवाः शब्दाः नाम यज्ञ इत्यस्मात् प्रातिपदकात् अध्यात्मादेष्ठञिष्यते इति वार्तिकेन ठञ्प्रत्यये आदिवृद्धौ ठकारस्य इका, था, स्थाने इकादेशे च యాజ్ఞి శబ్ద సిధ్యతిరే భవా శబ్దా ఇదనీ ప్రశ్న యాతి యా పఠంతి శబ్దా పఠనకర్తృత్వ కథం పఠనకర్తృత్వం కన పురుషస్ భవితుమర్హతి శబ్దానా పఠనకర్తృత్వం కథం ఇది త్ర ఇదం సమాధానం శబ్ క్వచిత్ పఠనకర్తృత్వస్థి పఠతి ప్రయోగ ఋషి నామ వేద వేద పఠతి కథం వేద న పఠతి కష్టన వేద విత్ వేదం పఠతి వేద కథం పఠతి శబ్దాత్మక వేదస్ పఠనే కర్తృత్వీకృతం ఏమే शृणोत ग्रावाणः हे ग्रावाणः शृणोत शब्दस्य अर्थः भवति पाषाणः इति अर्थः अथवा पर्वतः इति वा अर्थः अतः अचेतनं पर्वतं वा अचे अचेतनान् पर्वतान् वा अचेतनान् पाषाणान् वा उद्दिश्य शृणोत इति कथं वक्तुं शक्यते इति चेत्

వేద న పఠతి వేద ఉపదిశతి కథం ఇది చేత అత్రిద్ వైదికీ ప్రక్రియా అస్మాభ విచారణీయ దర్శపూర్ణమాసాభ్యాం జుహోతికం వాక్యం అత్ర దర్శపూర్ణమాసాంగత్వేన ప్రయాజ అర్శపూర్ణమాసాంగ కేచన కన విహి ఇత్యుక్తే प्रधान यागत् प्राक् प्रधान हाय हाय यागह तस्मात् प्राक् इज्ञान्ते इति प्रयाजः प्राप्त्युपसर्गपूर्वकं यजा देवपूजा संगत ग्रन्थाने श्रीचित्स्माद्धातोऽह घैयं प्रत्ये अदुबधाय इदं सूत्रेण अपदादीर्घेचा प्रयाजः ह इति सिद्धितः एवं स्थिते

यजमानः उदरव्यथावान् स्यात् नाम उदरे यथा भवति चेत् अथवा संवत्सरमध्ये तस्य महती विपत्तिः काचन आयाति चेत् तदानीम् नैमित्तिकीं पुनराधानेष्टिम् विधाय तत्र इदमाम्नातम् किमिति प्रयाजा सविभक्तिकाः कार्याः तस्मिन् समये

प्रकृति सहित प्रत्यय अथवा प्रत्यय सहित प्रकृति प्रयोक्तव्या प्रकृति अवती अग्नि अतएव निरुक्ते देवता अत किता प्रयाजायाजा नाम प्रयाजयागेषु अथवा अयाजयागेश इति प्रश्ने ఆగ్నేయ ఆనే స్థితి నిరుక్తే సమాహిత అత్ర ప్రయాజా ప్రయాజయాగసంబద్ధా మంత్రా తథాచ పూర్వోక్త పంచ ప్రయాజ ప్రయాజమంత్రా సంత సమిధతి తనూనపాతం యజతి ఇడో యజతి బరిహర్యజతి స్వాహకాజతి एतेषु पञ्चसु आदितः ये चत्वारः सन्ति नाम समिधो यजति तनूनुपातम् यजति इडो यजति बर्हिर्यजति नाम स्वाहाकारिमिजति इत्येकम् विहाय तत्र चतस्रः विभक्तयः अग्निशब्दप्रकृतिकाः पठ्यन्ते इति श्रौतग्रन्थेषु द्रष्टव्यम् इति शब्दकौस्तुभे

ये यजामहे भोर्भस्वो अग्निना अग्ने आज्यस्य व्ये चतुर्थः ये यजामहे वेतु बहिरग्निम्ने आज्य अत्र एतेषु चतुर्षु मन्त्रेषु सप्तम्येकवचन तृतीय एकवचन एकवचन रूपाः

अनेनैव आशयेन भगवता भाष्यकृता प्रोक्तं यथा न चान्तरेण व्याकरणं प्रयाजाः सविभक्तिकाः शक्याः कर्तुम् इति अन्तरेण व्याकरणमित्युक्ते व्याकरणशास्त्रं विना इत्यर्थः अत्र अन्तरान्तरेण युक्ते इति सूत्रेण व्याकरणशब्दा द्वितीया भक्तिः भवति एवम् न चान्त्रेण व्याकरणं प्रयाजाः इत्युक्ते पौर्मुक्तया रीत्या प्रयाजयागपिताः मन्त्राः सविभक्तिकाः इत्युक्ते विभक्तिसहिताः न शक्याः प्रयोक्तुं न शक्यन्ते कदा न शक्यन्ते व्याकरणम् विना न शक्यन्ते अतः अवश्यं व्याकरणशास्त्रम् अध्येतव्यमेव इति विभक्तिं कुर्वन्ति इति इतीदम् आनुषङ्गिकम् प्रयोजनम् व्याकरणशास्त्राध्ययनस्य आवश्यकतां सूचयति अनया रीत्या अस्मिन् पाठे यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिम् कुर्वन्ति त्रयाणां या शब्दानुशासनस्य आनुषङ्गिकप्रयोजनानाम् विषये एतावता विचारः कृतः इति